ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 21तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 21तमे पाठे तत्र सर्वादौ तावत् अस्माभिः ऊधसोऽनङ् इति सूत्रे विमर्शः कृतः। अस्य सूत्रस्य तत्र अर्थः तु विगतपाठे एव दृष्टः आसीत् यत् ऊधोऽन्तस्य बहुव्रीहेः अनङादेशः स्यात् स्त्रियाम् इति। ततः अग्रे मूले उक्तम् इत्यनङीकृते टाप् ङीप् निषेधेषु प्राप्तेषु। अनङ्कृतः चेत् तर्हि तत्र टाप् इति अपि च ङीप् निषेधः च प्राप्तः भवति। तत्सर्वं पूर्वम् अस्माभिः पठितमेव। ततः तत्र सूत्रम् अग्रे पठितं ङीष् विधायकं बहुव्रीहेरूधसो ङीष् इति। तस्य अर्थः दृष्टः। ऊधोन्तात् बहुव्रीहेः नाम ऊधस् इति अन्ते भवति यस्य बहुव्रीहेः तस्मात् बहुव्रीहेः ङीप् स्यात् स्त्रियाम् इति। कुण्डोध्नी इति तत्र रूपं साधितं ङीपि सति। अल्लोपो न इत्यनेन अल्लोपः अपि दृष्टः। ततः स्त्रियां किं प्रत्युदाहरणं दृष्टं। कुण्डोधो धैनुकं नाम इदं धैनुकं कुण्डोधः वर्तते। अतः अन्यपदार्थः नपुंसकलिङ्गे वर्तते इति कृत्वा कुण्डोधशब्दः अपि नपुंसकलिङ्गे एव भवति इति कृत्वा अत्र ङीष् न भवति इति। न च ऊधसोऽनङ् इत्यपि भवति नाम तदपि न भवति इति भावः। अग्रे उक्तं तदेव इहानङपि न नाम अत्र अनङपि न भवति इति। कुतः तद्विधौ स्त्रियाम् इत्युपसङ्ख्यानात् नाम तत्र स्त्रियाम् इति वार्तिकम् उच्यते। अतः स्त्रियाम् इति वार्तिकमपि ऊधसोऽनङ् इति सूत्रसम्बद्धं यद्भवति वार्तिकमिदं तदपि अस्माभिः पठितं। ततः संख्याव्ययादेर्ङीप् इति अग्रे अस्माभिः सूत्रं पठितं। तत्र उक्तं यत् संख्याव्ययादेः ऊधोन्तात् स्त्रियां ङीप् स्यात् इति। तस्य अर्थः व्याख्यात्रा उक्तः। मूले तु अयं ङीषः अपवादः भवति। ङीप् ङीषोः च भेदः तत्र स्वरार्थः भवति इति अपि अस्माभिः श्रुतं। ततश्च तत्र द्यूध्नी अत्यूध्नी इति एतद्रूपद्वयं साधितं संख्यापूर्वम् अव्ययपूर्वकं च। ततः बहुव्रीहेः इत्येव नाम अत्रापि बहुव्रीहेः इत्यस्य अनुवर्तनं भवति इति भावः। अतः ऊधोक्रान्तात् ऊधः अतिक्रान्ता इति अत्र ङीप् न भवति। तत्र तदेव नाम अत्यूधस् इति शब्दस्य प्रथमाविभक्तेः एकवचने अत्यूधाः इत्येव भवति इति। अत्यूधाः अत्यूधसो अत्यूधसः। ततः दामहायनान्ताच्च इति सूत्रम् अस्माभिः पठितं। तस्य अर्थः दृष्टः। संख्यादेः बहुव्रीहेः दामान्तात् हायनान्ताच्च ङीप् स्यात् इति। ततश्च तत्र उदाहरणानि दृष्टानि। ततः पूर्वमुक्तं दामान्ते डाप् प्रतिषेधयोः प्राप्तयोः हायनान्ते टापि प्राप्ते वचनम् इति। नाम डापि अपि च ङीप् प्रतिषेधयोः प्राप्तयोः इति भावः तत्र अस्माभिः दृष्टः। नाम एतदर्थम् अस्य सूत्रस्य आरम्भः कृतः वर्तते इति दृष्टं। तदनन्तरं द्विनाम्नि
इति उदाहरणं तत्र द्विदाम्नी इति उदाहरणं साधितं। ततः अग्रे उक्तम् ग्रहण अननुवृत्तेः उद्दामा बडव इत्यत्र डाप् ङीप् निषेधावपि पक्षे स्तः। तथा उद्दाम इति रूपमपि तत्र साधितं। ततश्च द्विहायनी बाला इति हायनान्तस्य उदाहरणं दृष्टं। तत्र वार्तिकद्वयं दृष्टं। त्रिचतुर्भ्यां हायनस्य णत्वं वाच्यम् इति त्रिहायणी चतुर्हायणी इत्यादिषु णत्वं पठितं। किञ्च वयोवाचकस्य एव हायनशब्दस्य ङीपणत्वं चेष्यते इति किञ्चन अन्यत् वार्तिकमपि तत्र पठितम्। अतः त्रिहायणी चतुर्हायणी इति रूपद्वयं तत्र साधितं। वयोर्थः यत्र न भवति तत्र उक्तं मूले वयसोऽन्यत्र द्विहायना त्रिहायना चतुर्हायना शाला इति इमानि रूपाणि भवन्ति इति। ततः अग्रे सूत्रं पठितं नित्यं संज्ञाच्छन्दसोः इति। तस्य अर्थः दृष्टः। अजन्तात् बहुव्रीहेः उपधालोपिनः ङीप् स्यात् संज्ञाच्छन्दसोः इति। सुराज्ञी नाम नगरी इति तत्र उदाहरणं साधितं। ततश्च नाम यत्र संज्ञात्वम् अथवा छन्दस्त्वं न भवति तत्र तु उक्तमेव अन्यत्र पूर्वेण विकल्पः एव। नाम सुराजा सुराज्ञी इति यथा पूर्वमस्माभिः रूपाणि साधितानि तद्वत् डावुहाभ्याम् अन्यत्र स्याम् इत्यादिकं। वेदे तत्र उक्तं वेदे तु शतमूर्ध्नि इति। वेदे तत्र शतमूर्ध्नि इति रूपं भवति। अत्रापि तदेव नाम नित्यतया ङीप् प्रत्ययः भवति इति, विकल्पः न भवति इति। ततश्च सूत्रमग्रे पठितमस्माभिः केवलमामकवाहगदेह पापापरसमानार्यकृतसुमङ्गलभेषजाच्च इति। तस्य अर्थः दृष्टः। एभ्यः नवभ्यः नित्यं ङीप् स्यात् संज्ञाच्छन्दसोः इति। तत्र अथोत इन्द्र केवलीर्विषः अत्र अस्मिन् वेदमन्त्रे केवलीः इति एवं खलु। मामकी तनु अत्र मामकी इति नित्यतया तत्र ङीप् भागधेयी पापी भागधेयशब्दात् ङीपि भागधेयी पापशब्दात् पापी अपरशब्दात् ङीपि अपरी समानशब्दात् ङीपि समानी आर्यकृत इत्येतस्मात् ङीपि कार्यकृती सुमङ्गल इत्येतस्मात् सुमङ्गली भिषज इत्येतस्मात् भेषजी इत्यादीनि रूपाणि साधितानि। संज्ञाच्छन्दसोः नित्यतया ङीपेव संज्ञात्वं नास्ति छन्दो विषयत्वं नास्ति यदि तर्हि तु केवला इति एवं रीत्या इमानि रूपाणि तत्र द्रष्टव्यानि इति। मामकग्रहणे तत्र मामकविषये तत्र विशेषः उक्तः। मामकग्रहणं नियमार्थं तत्र नियमार्थं भवति। कः नियमः विवक्षितः इति चेत् अण्णन्तादेव सिद्धेः अण्णन्तत्वादेव ङीप् सिद्धिः भवति खलु। अतः नियमार्थं नियमः कः तेन लोके असंज्ञायां मामिका असंज्ञायां गम्यमानायां लोके तत्र मामिका तत्र टाबेव भवति। तत्र अण्णन्तत्वे सत्यपि टाप् अण्णन्तत्वे सत्यपि टिड्ढाणे इत्यादिना ङीप् न भवति मामिका इत्येव भवति इति। नियमार्थम् अत्र मामकशब्दस्य ग्रहणं कृतं वर्तते सूत्रकारेण इत्यर्थः। एवं ततः अस्माभिः अग्रिमं सूत्रम् आरब्धं तत्र अन्तर्वत्पतिवतोर्नुकु इति। अस्य सूत्रस्य अर्थः तु अस्माभिः दृष्टः। तत्र एतयोः स्त्रियां नुक् स्यात् इति। तत्र एतयोः नाम कयोः अन्तर्वत् इति शब्दः पतिमत् इति च यः शब्दः आभ्यां प्रातिपदिकाभ्याम् उपसर्जनभूताभ्यां यतोहि अनुपसर्जनात् इति अनुवृत्तम् इत्युक्तं खलु।
नैव अनयोः द्वयोः प्रातिपदिकयोः अन्तर्वत् पतिवत् इत्यनयोः नुक् इत्यस्य आगमः भवति स्त्रीत्वविवक्षायाम् इति उच्यते। एवं खलु। अतः प्रकृते एतत् शब्दद्वयमादाय अस्माभिः उदाहरणम् अग्रे उदाहरणविषये चर्चा कर्तव्या वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अन्तर्वत्पतिवतोर्नुक् एतयोः स्त्रियान् नुगिति कित्वसामर्थ्यात् अयमागमः न तु प्रत्ययः। नाम नुक् इति प्रत्ययः नास्ति, आगमः एव अस्ति। कित्वात् अन्तावयवः नाम आद्यन्तौटकितो इति परिभाषायाः उपस्थित्या इति भावः। अग्रे उक्तम् अन्तर्वत् न इति नास्ति, न इति अस्ति इति मया उक्तं, तत् परिष्करणीयमिति। अन्तर्वत् न यतोहि नुकः न इति व्यञ्जनम् अवशिष्यते। अन्तर्वत् न पतिवत् न इति स्थिते आह। एवं खलु। इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयञ्च पाठः एकविंशतितमः पाठः अस्माकं क्रमे तत्र प्रवृत्तः स्त्रीप्रत्ययप्रकरणस्य। अधुना अस्माकं क्रमे 22तमः पाठः स्त्रीप्रत्ययप्रकरणस्य अधुना अग्रे भवति आरब्धः। तत्र 22तमस्य पाठस्य आरम्भं वयं व्याख्यातः कुर्मः। कथयति ऋन्नेभ्यो ङीप् इति मूले उक्तं खलु। ऋन्नेभ्यो ङीप् एवं खलु। नाम नान्तत्वमायातं खलु। नुकि सति नान्तत्वमायातं खलु। अन्तर्वत् न पतिवत् न अयं तु अन्तावयवः भवति। मित् यदि भवति स्म नुम् इति तदा तु अन्त्यः यः स्वरः तस्मात् परतः आगत्य तिष्ठति स्म तकाराच्च पूर्वं, परन्तु तथा नास्ति। अयं मित् नास्ति, अयं कित् अस्ति। कित् चेत् अन्ते एव तिष्ठति। तर्हि अन्तर्वत् न इ पतिवत् न इ अन्तर्वत्नी एवं खलु। पतिवत्नी इति रूपद्वयम् अत्र वस्तुतः सिद्धम्, एतावता सिद्धम्, अन्यत् किमवशिष्टम् एतावता। अन्तर्वत्नी पतिवत्नी इति रूपद्वयं सिद्धं। यतोहि तत्र ऋन्नेभ्यो ङीप् इत्यनेन ङीप् ततः सुबुत्पत्तिः हल्ङ्यादिना सोरलोके सति अन्तर्वत्नी पतिवत्नी इति रूपद्वयं सिद्धं भवति। सम्यक्। इदानीं प्रकृते अनयोः द्वयोः शब्दयोः नाम अन्तर्वत् इति यः शब्दः वर्तते, अपि च पतिवत् इति यः शब्दः वर्तते, तयोः शब्दयोः द्वयोः विषये कश्चन विशेषः अत्र उच्यमानः वर्तते। कथयति गर्भिण्याम् इति व्याख्याता इङ्गितं करोति। गर्भिण्याम् इति मूले द्रष्टव्यम्। तत्र गर्भिण्यां जीवद्भर्तृकायाञ्च एवं खलु। नाम तत्र गर्भिणी स्यात् एवं खलु। अपि च जीवद्भर्तृका जीवन् अस्ति, जीवन् भर्ता यस्याः सा जीवद्भर्तृका नाम यस्याः पतिः जीवावस्थायाम् अस्ति इति च प्रकृतिभागौ निपात्येते इति। नाम अन्तर्वर्त्नी इति यः प्रथमः शब्दः वर्तते, अन्तर्वर्त्नी इत्यत्र यः प्रथमः मूलशब्दः वर्तते, कः सः? अन्तर्वत् इति इत्यस्य खलु सः मूलशब्दः। अपि च पतिवत्नी इत्यत्र च मूलशब्दः यः अस्ति, कः? पतिवत्। तत्र तस्मिन् नाम एतत् शब्दद्वये किं किं कस्मिन् कस्मिन् अर्थे निपात्यमानं वर्तते तदुच्यमानं वर्तते। गर्भिण्यां जीवद्भर्तृकायां अन्तर्वत् शब्दः इत्यत्र प्रकृतिः का? अन्तर्। प्रत्ययः कः? मतुप्। मतुप् इति प्रत्ययो भवति। ततश्च एवमेव
तत्र पतिवत् इत्यत्र प्रकृतिः का पति, प्रत्ययः कः मतुप्। तर्हि उभयत्रापि प्रकृतिप्रत्ययभागौ क्रमशः गर्भिण्यर्थे जीवद्भर्तृकार्थे च निपात्येते इति भावः। व्याख्याता कथयति गर्भिण्यां जीवद्भर्तृकायां च स्त्रियाम् अन्तर्वत् पतिवत् इति प्रकृतिभागौ नुक्सन्नियोगेन निपात्येते इति इत्यर्थः। नुक्सन्नियोगेन नाम नुका सहि नुक् यदा भविष्यति, तत्र नुक् यदा आगमिष्यति तदा एव एवम् अर्थः तत्र स्वीकार्यः इति भावः। नुक्सन्नियोगेन नाम नुकि सति एव अयमर्थः तत्र ग्राह्यः। प्रकृतिप्रत्ययोः अयमर्थः तदैव तत्र ग्राह्यः इति भावः। तत्र उक्तं वार्तिकमेतत् नाम इदं वार्तिकम् अस्ति। वार्तिकस्यैव व्याख्यानपरतया तत्र मूले वचनम् उक्तं वर्तते। नाम भाष्ये पठितस्य वार्तिकस्य अर्थपरतया अत्र लेखनं कृतं वर्तते इति भावः। तर्हि अग्रे कथयति व्याख्याता कतरस्मिन् किं निपात्यते इत्यत आह। नाम द्वयोः अपि शब्दयोः मध्ये कस्मिन् शब्दे कस्य निपातनं क्रियते इति कथ्यते अधुना। तर्हि तत्र उच्यते किम्, अग्रे कथयति तत्रेति। तत्र इत्यस्य अर्थं कथयति व्याख्या तयोर्मध्ये इति। नाम अन्तर्वत् पतिवत् इत्यनयोः मध्ये अन्तः, नाम अहं विभज्य पठन् अस्मि मूले। अन्तः अस्ति अस्यां गर्भः इति विग्रहे अन्तःशब्दस्य अधिकरणशक्तिप्रधानतया अस्ति सामानाधिकरण्यात् अप्राप्ते मतुप् निपात्यते। कथयति व्याख्याता अन्तः अस्ति अस्यां गर्भः इति विग्रहे अप्राप्तः मतुप् निपात्यते इत्यन्वयः। नाम अस्याः अन्तः गर्भः अस्ति अथवा अन्तः अस्ति अस्यां गर्भः इत्येतस्मिन् अर्थे तत्र अन्तर् इति रेफान्तशब्दात् मतुप् इति प्रत्ययः यः भवति तस्य निपातनं क्रियते। व्याख्याता कथयति कथम् अप्राप्तिः मतुपः इत्यतः। नाम मतुपः अत्र अप्राप्तिः कथं भवति। अन्तःशब्दस्य इत्यादि अभावादित्यन्तं मूले उक्तं खलु। अन्तःशब्दस्य अधिकरणशक्तिप्रधानतया अन्तःशब्दः यः अत्र वर्तते सः अधिकरणशक्तिप्रधानः वर्तते। अन्तः कोऽर्थः, अन्तः यः भागविशेषः वर्तते अथवा स्थलविशेषः वर्तते तस्मिन् इत्यर्थः। अतः अधिकरणशक्तिप्रधानः अस्ति सः शब्दः। कथयति प्रधानतया अस्ति समानाधिकरण्या भावात्। नाम अस्ति इत्यनेन सह तत्र समानाधिकरण्यत्वं नास्ति। तद् अस्य अस्ति तद् अस्मिन् अस्ति इति। तद् अस्य अस्ति तत् अस्मिन् अस्ति तत्र तत् इति यत् वयं तत्र स्वीकुर्मः तद्धितेषु तदस्यास्त्यस्मिन् इति मतुप् प्रत्ययः विधीयते खलु तत्र। तर्हि तत् अस्य अस्ति तत् अस्मिन् अस्ति तर्हि तत्र तत् इति यद् भवति तद् प्रथमान्तं भवति। तस्य च अस्ति इत्यनेन सामानाधिकरण्यं भवति। तदेव व्याख्याता अत्र विवरणं कुर्वन् अस्ति तदस्यास्त्यस्मिन् इति मतुविधि सूत्रेण अस्ति सामानाधिकरण्यात् कर्तृकारकप्रधानप्रथमान्तात् मतुप्रत्ययः विहितः। एवं खलु। कर्तृकारकप्रधानप्रथमान्तात् मतुप्रत्ययः विहितः। नाम प्रथमान्तात् मतुप्रत्ययः विधीयते। अतः एव तत् अस्य अस्ति। यथा बुद्धिः अस्य अस्ति, बुद्धिः इति प्रथमान्तं भवति।
बुद्धिः अस्य वर्तते, बुद्धिः अस्मिन् वा वर्तते, तस्मिन् अर्थे बुद्धिः बुद्धिसु इति प्रथमान्तात् मतु प्रत्ययः विधीयते। पश्चात् सु इत्यस्य लोपः भवति, बुद्धिमत् इति शब्दः सिद्धः भवति। अत्र तथा नास्ति। अत्र अन्तर् इति यः शब्दः वर्तते सः शब्दः अधिकरणशक्तिप्रधानः, न तु तस्य कर्तृत्वं वर्तते इति भावः। तद् शब्दस्वाभाव्यात् भवति। तदेव कथयति व्याख्याता तत्र उदाहरति अपि। यदा मया बुद्धिमान् इति उदाहृतं खलु, सः उदाहरति यथा गौः अस्य अस्ति इति, गोमान् इति। तदेव कथयति अग्रे, प्रकृते तु प्रथमान्तः कर्तृकारकप्रधानः गर्भशब्दः, एवं खलु। कर्तृकारकप्रधानः गर्भशब्दः वर्तते। गर्भशब्दः एव अस्ति समानाधिकरणः, नाम तस्य अस्ति इति क्रियापदेन समानाधिकरण्यत्वं वर्तते। न तु अन्तःशब्दः अस्ति इति क्रियया समानाधिकरण्यं न भजते। कुतः? तस्य अधिकरणकारकप्रधानतया अस्ति समानाधिकरण्य असम्भवात् इति। एवं खलु। तत्र समानाधिकरण्यं कुतः ग्राह्यं नाम, कथं निर्णेतव्यं नाम, सूत्रे यदुच्यते, सूत्रे किमुच्यते, तत् अस्ति इत्युच्यते। एवं खलु। अस्ति इति क्रियायाः अन्वयः तत् इत्यनेन सह वर्तते इति भावः। अस्य अस्ति, अस्मिन् अस्ति इति तत्र प्रत्ययविधानार्थम् एवम् अपेक्षा नोच्यते। तत्र प्रथमान्तात् प्रत्ययः भवतु इति अपेक्षा तत्र क्रियते। केन? तदस्य अस्मिन् इति मतु इत्यनेन सूत्रेण कथयति। अतः अप्राप्तौ मतुप् निपात्यते इत्यर्थः। अतः मतुप् न प्राप्तः, सः मतुप् अन्तर् इति अधिकरणप्रधानादपि शब्दात्, अधिकरणशक्तिप्रधानादपि शब्दात् अत्र निपात्यते। एवं खलु। कथयति ततश्च मादुपधायाश्च मतोर्वोयवादिभ्यः इति मकारस्य वत्वे, नाम अन्तर्मत् इति भवति वस्तुतः मतुपि सति स्थितिः निपातनवशात्। तस्य पुनः अग्रे पठिष्यते तद्धितेषु अस्माभिः। मादुपधायाश्च मतोर्वोयवादिभ्यः इत्यनेन मकारस्य वकारः भवति, अन्तर्वत् इति जायते। कथयति अन्तर्वत् इति प्रकृतिभावः सम्पद्यते इति भावः इति। एवं खलु। अन्तर्वत् इति प्रकृतिभावः सम्पद्यते, अन्तर्वत्नी। नाम अत्र टेर् लोपः वा न भवति, तथैव अन्तर्वत् इति शब्दः तथैव तिष्ठति। अस्मात् नुक् भवति। अन्तर्वत् नान्तलक्षणः ङीप् च भवति, तत्र ऋण्येभ्यो ङीप् इति उक्तमेव। अतः अन्तर्वत्नी इति रूपं भवति। कोऽर्थः? गर्भिणी इत्यर्थः। एवं खलु। अत एव तत् स्पष्टतया उक्तमेव खलु मूले, गर्भिण्यां जीवदभर्तृकायां च इति। एवं खलु। अग्रे कथयति पतिपत्नी इत्यत्र तु वत्त्वन्निपात्यते। नाम अत्र तु सामानाधिकरण्यम् अस्ति एव, अतः मतुप् तु सम्भवति। मतुप् अत्र न निपात्यते, अत्र वत्त्वमेव केवलं निपात्यते। तद् कथयति अग्रे किं, पतिः अस्याः अस्ति इति विग्रहे तदस्यास्त्यस्मिन् इति मतुप् इति मतुपः मकारात् इति मतुपः मकारस्य मादुपधायाश्च मतोर्वोयवादिभ्यः कथयति परत्वा, नाम इति सूत्रेण, नाम मादुपधात् परत्वाभावेन एवमेव, नाम मादुपधात् परत्वं नास्ति, मकारोपधत्वम् अथवा अदुपधत्वं वा अपेक्षितं भवति। अन्तर्वत् इत्यत्र तु अन्तर् इत्यस्य अदुपधत्वमासीत्, अतः ततः परतः विद्यमानस्य मतुपः मकारस्य वकारः जातः। तदिदं सर्वम् अस्माभिः मादुपधायाश्च मतोर्वोयवादिभ्यः इत्यत्र पठिष्यते इत्युक्तमेव। अतः प्रकृते तदेव पति इति शब्दः यः वर्तते सः मादुपधः नास्ति, सः तु
तोपधः वर्तते, तकारः तत्र उपधायां वर्तते, उपधाभूतः वर्तते, एवं खलु। तर्हि तत्र उच्यते मकारस्य मादुपधात् परत्वाभावेन मादुपधायाः इति वक्तुम् अप्राप्तं निपात्यते इत्यर्थः। नाम मादुपधायाश्च मतोर्वयोगिवादिभ्यः इत्यनेन सूत्रेण वक्तुं न प्राप्तं भवति, अतः तद् वक्तुम् अत्र निपात्यते इति भावः। सम्यक्, एवं खलु। अतः पतिपत्नी कोऽर्थः? जीवद्भर्तृका इति, यस्याः पतिः जीवन्नस्ति इति, सा पतिपत्नी भवति इति भावः। ततः अग्रे कथयति, प्रत्युदाहरणं द्विती। मूले कथयति खलु, प्रत्युदाहरणं तु अन्तः अस्ति अस्यां शालायां घटः इति भवति इति भावः। एवं खलु। तर्हि अत्र पश्यतु, अत्र अन्तः अस्ति अस्यां शालायां घटः, अत्र अन्तर्वत् इति न भवति, मतु प्रत्ययः वा नुक् वा अत्र न भवति। अत्र अन्तः अस्ति अस्यां शालायां घटः इति वाक्यमेव भवति। अत्र शाला अन्तर्वत्नी न भवति। कुतः? यतोहि तत्र शाला कदापि गर्भिणी न भवति खलु, वा न वा? तदेव व्याख्यातः अत्र कथयति, गर्भिण्यामेव, नाम गर्भिण्याः अर्थे एव मतुप् निपातनात् अन्तः अस्ति अस्यां शालायां घटति विग्रहवाक्यमेव न तु मतुप् इत्यर्थः। नाम इदं वाक्यत्वेन एव व्यवहर्तव्यम्, अत्र मतुप् न भवति इति भावः। एवं खलु। अग्रे कथयति, पतिमती पृथिवीति, पतिमती पृथिवी कथयति, जीवद्भर्तृकायामेव वत्वनिपातनात् इह वत्वाभावेति भावः। एवं खलु। पृथ्वी अस्ति, तस्याः भर्ता तु कदापि मरणं न प्राप्नोति खलु, तस्याः भर्ता कः? ईश्वरः अस्ति, वा न वा? अतः तत्र जीवद्भर्तृकत्वं वा अथवा मृतभर्तृकत्वं वा इति न भवत्येव। अथवा तस्याः भर्ता यथा लौकिकः अर्थः अत्र विवक्षितः वर्तते, भर्तृकत्वं भवेत् इति, तथा जडभूतायै पृथिव्यै न तत्सङ्गच्छते। अतः तत्र वत्वनिपातनं न भवति। मादुदाहयाश्च इत्यस्य अप्राप्तौ सत्यां तत्र मकारः सः तथैव तिष्ठति इति भावः। अतः पतिमती एषा पृथ्वी वर्तते इत्यर्थः। तत्र भिन्नः अर्थः पतिशब्दस्य स्वीकर्तुं शक्यते, ईश्वरः वा स्वामी वा। तत्र जीवद्भर्तृकायाम् इत्यत्र तु भर्तृर्थः स्वीक्रियते, प्रकृते तु भर्तृर्थः नास्ति, भर्ता इति अर्थः नास्ति इति भावः। भर्तुः भिन्नः अर्थः अत्र वर्तते, अतः वत्वस्य निपातनमपि न भवति इति भावः। सम्यक्। इति अस्ति कश्चन अत्र विशेषः। समीचीनं। ततः अग्रे अत्र सूत्रमुच्यते। सूत्रमस्ति एवं, पत्युर्नो यज्ञसंयोगे इत्यस्ति। तत्र पत्युः इति एकं पदं भवति, नो नाम नः इति अपरं पदं भवति, पत्युः इति षष्ठी भवति। षष्ठीविभक्तेः एकवचनं भवति कस्य शब्दस्य? पति इति शब्दस्य इकारान्तस्य। नः इति तु तत्र प्रथमान्तं भवति,
तत्र अकारः उच्चारणार्थकः भवति, न इति व्यञ्जनमेव तत्र विवक्षितमिति भावः। ततः अग्रे उच्यते स्त्रियाम् इत्यधिकृतम् इति। एवं खलु स्त्रियाम् इति अयम् अधिकारः तत्र लभ्यते। अतः उच्यते तदाह पतिशब्दस्येति मूले सूत्रार्थः द्रष्टव्यः। पतिशब्दस्य नकारादेशः स्यात् यज्ञेन सम्बन्धे इति सूत्रस्य अर्थः। कथयति यज्ञेन इति यज्ञसम्बन्धः, यज्ञेन सह स्वामितया सम्बन्धः इत्युच्यते। नाम स्वस्वामिभावसम्बन्धः अत्र वर्तते, अतः स्वामितया सम्बन्धः इति उच्यते। कथयति यज्ञफलभोक्तृत्वम् इति यावत् इति। यज्ञफलभोक्तृत्वं वर्तते कस्याः? पत्न्याः। अतः पतिशब्दस्य अयं नकारादेशः उच्यते। नाम पतिशब्दे अपि अन्ते यः इकारः वर्तते खलु, तस्य स्थाने नकारः भवति। तदाह किम् आह तत्कर्तृकस्येति। ततः पूर्वं तु उदाहरणं प्रदत्तं, किं वसिष्ठस्य पत्नी इति। तत्र पति इति शब्दः यः वर्तते तस्य तदेव इकारः यः, तस्य इकारस्य स्थाने नकारः भवति। नकारः यदा अन्ते लब्धः तर्हि शब्दः कथं सम्पन्नः भवति? पत्न इति। ततः पत्न इत्यवस्थायां नान्तलक्षणनीं तत्र सम्पन्नः भवति। पत्न ई पत्नी इति च रूपं तत्र सिद्धं भवति। सम्यक्। तर्हि तत्र अग्रे अधुना उच्यते वसिष्ठ नाम किमुक्तं तत्कर्तृकस्य इति। कथयति तत्कर्तृकस्य यज्ञस्य फलभोक्तृ इत्यर्थः। नाम यज्ञस्य कर्ता, नाम सः कर्ता यस्य, कस्य? यज्ञस्य। कः वर्तते? वसिष्ठः कर्ता वर्तते। कस्य? यज्ञस्य वर्तते। तत्कर्तृकस्य यज्ञस्य फलभोक्त्री, नाम तस्य यज्ञस्य फलस्य तत्र तत्र प्राप्त्री, नाम सा तस्य फलं प्राप्नोति इति भावः। कुतः? दम्पत्योः सहाधिकारात्। पश्यन्तु, यज्ञे दम्पतीभ्यां यज्ञः क्रियते। एकः पतिरेव यज्ञः कर्तुं न शक्यते, अथवा पतिनैव पत्यैव यज्ञः कर्तुं न शक्यते, पत्नी अपि अपेक्षिता। यतोहि सहाधिकारः तस्याः तत्र वर्तते इति। एवं खलु। अग्रे कथयति ननु वसिष्ठकर्तृकयज्ञस्य वसिष्ठस्य एव फलभोक्ता, वसिष्ठकर्तृकस्य वसिष्ठः एव फलभोक्ता इति उचितं, न तु तत्स्त्र्यपि, नाम तस्य स्त्री अपि फलभोक्त्री इति न। कुतः? स्वर्गकामः इत्यादि पुल्लिङ्गशब्दैः पुंसः एव अधिकारावगमात् स्वर्गकामो यजेत इति खलु उच्यते। अतः तत्र स्वर्गकामः इत्युक्तं, न तु स्वर्गकामा इत्युच्यते। नाम तत्र पुल्लिङ्गः एव प्रयुक्तः, अतः वसिष्ठः एव तत्र भवतु। एवं खलु। वसिष्ठः एव फलभोक्ता भवतु, न तु तत्पत्नी अपि। कथयति इत्यतः दम्पत्योः सहाधिकारः, तन्मूले उक्तं खलु दम्पत्योः सहाधिकारः। नाम यज्ञकर्मणि
उभयोरपि पतिपत्न्योः अधिकारो भवति इति भावः। मिलित्वा एव अधिकारः भवति इति भावः। कथयति एतच्च प्रकृतसूत्रे भाष्ये स्पष्टं। नाम पत्युर्नो यज्ञसंयोगे इत्यस्मिन् भाष्ये इदं स्पष्टीकृतं वर्तते इति भावः। एवं खलु कथयति अतएव पूर्वमीमांसायां षष्ठस्य प्रथमपादे नाम मीमांसाशास्त्रे लिङ्गविशेषनिर्देशात् पुंयुक्तम् ऐतिशायनः इत्यधिकरणे स्ववतोस्तु वचनात् एककर्म्यं स्यात् इत्यधिकरणे च दम्पत्योः सहाधिकारः सिद्धान्तितः प्रपञ्चितं चैतदस्माभिः अध्वरमीमांसा कुतूहलवृत्तौ इति। नाम उभाभ्यां प्रवर्तनीयं। तत्र मीमांसादीनि शास्त्राणि अपि प्रमाणभूतानि भवन्ति। तत्रत्याः सन्दर्भाः अत्र व्याख्यात्रा प्रदत्ताः। अतः उभयोः सहाधिकारः वर्तते। अतः सापि यज्ञस्य फलस्य भोक्तृत्वं भजते। अपि च पत्या सह उपविश्य सापि यज्ञगतं संयोगं लभते। अर्थात् यज्ञं सापि कर्तुं शक्नोति इति भावः पत्या सह। यतोहि सहाधिकारः उभयोः वर्तते। अतः एतेन ज्ञायते स्त्रीणामपि यज्ञे अधिकारः वर्तते इति भावः। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं च सूत्रं भवति एवं विभाषा सपूर्वस्य इत्यस्ति। तत्र विभाषा इति एकं पदं भवति, प्रथमान्तम् इदं पदं भवति। सम्यक्। ततश्च सपूर्वस्य इति पदान्तरं भवति। तत्र पूर्वेण सहितः सपूर्वः अथवा सः पूर्वः, सः अर्थात् विद्यमानः पूर्वः शब्दः यस्य तत्सपूर्वं तस्य सपूर्वस्य इत्येवं विग्रहः अवगन्तव्यः। नाम तत्र पूर्वं कश्चन शब्दः तत्र भवेत् अथवा यदि भवति, कस्मात् पति इति शब्दात् पूर्वं कश्चन शब्दः, नाम समासस्य अयं विषयः। समासे एव पूर्वशब्दः कश्चन भवति। तदा तत्र विकल्पेन इदन्नत्वं भवति इति भावः। व्याख्याता कथयति पत्युर्न इत्यनुवर्तते गतसूत्रात्, प्रातिपदिकात् इत्यनुवृत्तं षष्ठ्या विपरिणतं पत्युरित्यनेन विशेष्यते तदन्तविधिः इति। अतः तदन्तविधिः भवति इति भावः। कथयति सपूर्वस्य इत्येतत् पतिशब्दान्तप्रातिपदिके अन्वेति पूर्वावयवसहितस्य इत्यर्थः। तदाह पतिशब्दान्तस्य इत्यादिना मूले सूत्रार्थः द्रष्टव्यः। पतिशब्दान्तस्य सपूर्वस्य प्रातिपदिकस्य नो वा स्यात्, नाम नकारादेशः विकल्पेन भवति इति भावः। वनवः कथयति यज्ञसंयोगाभावे अपि अप्राप्तविभाषा इयम्। वनवः नाम यज्ञसंयोग अभावे तत्र पूर्वेण सूत्रेण अत्र विकल्पः न प्राप्तः, अतः अप्राप्तविभाषा एषा वर्तते। नाम यज्ञसंयोगाभावे अत्र गतसूत्रेण न प्राप्यते एव नत्वम्, अतः अप्राप्तम् अत्र नत्वं वर्तते। अतः एषा अप्राप्तविभाषा वर्तते। चतुर्धा विभाषाश्च अस्माभिः पूर्वं पठिताः वर्तन्ते, भवन्तः स्मरेयुः अपि। अतः उदाहरति गृहपतिः गृहपत्नी इति। मूले उक्तं खलु गृहस्य पतिः गृहपतिः अथवा गृहपत्नी इति। स्त्रियाम् एषा व्यवस्था।
पुल्लिङ्गे तु गृहपतिः एव भविष्यति, परन्तु गृहस्य पतिः अर्थात् स्वामिनी पतिशब्दः पुल्लिङ्गे एव। यदि काचित् स्त्री अस्ति तर्हि सा अपि गृहपतिः एव भविष्यति, एवं खलु। अतः गृहपतिः एकं रूपं, पक्षे नत्वं भवति। गृहपत्नी तत्र नान्तलक्षणङि प्रवर्तते, रुन्नेभ्यो ङि इत्यनेन, अतः गृहपत्नी इति च रूपं तत्र भवति, रूपद्वयं भवति। तदेव कथयति व्याख्याता, नत्वपक्षे रुन्नेभ्यो ङि इति ङि कथयति। अत्र गृहपतिशब्दः पतिशब्दान्तः शब्दात्मकपूर्वावयवसहितश्च इति भावः, सपूर्वः वर्तते अत्र पतिशब्दः। तस्मात् पूर्वं गृह इति शब्दः वर्तते, अतः विकल्पेन नत्वम् इति भावः। एवं किल कथयति। न च ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति खलु उच्यते। इति निषेधः शङ्क्यः, नाम अयं तदन्तविधेः निषेधः अत्र न शङ्क्यः। कुतः? शूद्रा चामहत्पूर्वा जातिः इति लिङ्गेन तस्य स्त्रियाम् इत्यधिकारे अप्रवृत्तेरुक्तत्वात् इति अजाद्यतष्टापि तत्र व्याख्यायाम् उक्तं खलु। एवं खलु, नाम स्त्रियामिति अपत्याधिकारे ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति, नाम तदन्तविधेः निषेधः तत्र न प्रवर्तते इति भावः। समीचीनम् इत्यस्ति। अग्रे केचन विशेषाः उच्यमानाः वर्तन्ते, मूले अपि अत्रापि च। पश्यामः। कथयति ननु दृढः पतिः यस्याः, एवं खलु। इति बहुव्रीहौ दृढपतिः वा न वा? दृढपत्नी इति नत्वविकल्पः इष्यते, एवं खलु। दृढपतिः दृढपत्नी खलु इति रूपद्वयम् अपेक्षितं वर्तते। मूले साधयिष्यते अग्रे, एवं खलु कथयति। स तु न सम्भवति, नाम बहुव्रीहौ दृढपतिः दृढपत्नी इति नत्वविकल्पः इष्यते, परन्तु सः अर्थात् सः विकल्पः तु न सम्भवति। सः विकल्पः अत्र न सम्भवति। कुतः? अनुपसर्जनात् इत्यधिकारात्, एवं खलु। नाम अनुपसर्जनात् इति अधिकारः तत्र अनुवर्तते सर्वत्रापि, वयं जानीमः। अनुपसर्जनः नाम मुख्यः, न तु गौणः। गौणः उपसर्जनं कथयति। पतिशब्दस्य अत्र उपसर्जनत्वात्, एवं खलु। बहुव्रीहिः अस्ति, बहुव्रीहिः अस्ति चेत् उपसर्जनत्वमेव पतिशब्दस्य भवति। कुतः? तत्र अन्यपदार्थप्रधानः बहुव्रीहिः इति कृत्वा कथयति। न च अनुपसर्जनात् इति नात्र सम्बध्यते इति वाच्यं, तस्य अत्र सम्बन्धः नास्ति इति न वक्तव्यं। कुतः? उत्तरत्र अनुवृत्तये इहापि आवश्यकत्वात्, इतः अग्रिमसूत्रेषु अपि तस्य अनुवृत्तिः अपेक्षितैव, अतः तस्य सम्बन्धः अत्रापि वर्तते एव इत्यतः आह किमः अनुपसर्जनस्य इति मूले उक्तं खलु। अनुपसर्जनस्य इति उत्तरार्थम् अनुवृत्तम् अपि न पत्युः विशेषणं, पत्युः विशेषणं न भवति तत्। कुतः? कथयति। किन्तु तदन्तस्य, खलु मूले उक्तं खलु, न पत्युः विशेषणं किन्तु तदन्तस्य, परन्तु तदन्तस्य तद्विशेषणं भवति इति। तेन बहुव्रीहावपि इति, एवं खलु। तेन बहुव्रीहा नाम तदन्तस्य विशेषणम् अत्र अनुपसर्जनात् इति वर्तते। तदन्तश्च यः वर्तते तत्र दृढपति इति शब्दः, तस्य अन्यपदार्थभूतस्य तु प्राधान्यमस्ति एव खलु।
केवलस्य पतिशब्दस्य तत्र पतिशब्दस्यैव विशेषणम् अनुपसर्जनात् इति स्वीक्रियेत तर्हि तु पतिशब्दस्य केवलस्य प्राधान्ये सति तत्र विकल्पेन नत्वं स्यात्। परन्तु तच्च इह नेष्टम्, अत्र इष्टं वर्तते तदन्तस्य विकल्पेन नत्वं स्यात्। एवं खलु? तदन्तश्च यः वर्तते तस्य तु अन्यपदार्थभूतस्य तु प्राधान्यमस्ति एव, तदेकदेशस्य प्रतिशब्दस्य प्राधान्यं नास्ति इति भावः। यदि अनुपसर्जन इति अनुवृत्त्या लब्धं यत् तद् यदि समग्रस्य तदन्तस्य विशेषणत्वेन अत्र स्वीक्रियते तर्हि तु प्रकृते विकल्पेन नत्वस्य विधाने कष्टमेव न भवति। कथयति व्याख्याता सपूर्वस्येति पत्यन्तस्य श्रुतत्वेन तद्विशेषणतायाः एव न्याय्यत्वात्। नाम अयञ्च अर्थः कुतः लभ्यते? सपूर्वस्य, विभाषा सपूर्वस्य इत्यत्र पठितं खलु, सपूर्वस्य। अतः सपूर्वस्य इत्यस्य विशेषणत्वेन अत्र अनुपसर्जनात् इति विभक्तिविपरिणामेन एतेन सह सम्बध्यते। अनुपसर्जनस्य सपूर्वस्य प्रतिशब्दस्य इति भावः, अर्थात् पत्यन्तस्य इति भावः। पत्यन्तश्च अनुपसर्जनत्वं भजते एव, यतोहि पत्यन्तः यः शब्दः सा समासावस्था, समासावस्थायाम् अन्यपदार्थप्रधानत्वेन अन्यस्य तत्र अर्थः स्वीक्रियते। एवं खलु? कथयति अवान्तरवाक्यार्थबोधोत्तरमेव अनुपसर्जनत्वविशेषणप्रवृत्त्या, अवान्तरवाक्यं यद् वर्तते तस्य बोधात् अनन्तरमेव अनुपसर्जनत्वविशेषणप्रवृत्त्या, नाम अनुपसर्जनत्वविशेषणस्य प्रवृत्तिः जायते। अवान्तरवाक्यं किं नाम लौकिकविग्रहः, तस्य बोधनात् अनन्तरमेव तत्र समस्तपदं यत् जातं भवति तस्य अनुपसर्जनत्वविशेषणप्रवृत्त्या तत्काले सपूर्वस्य श्रुतत्वेन, तदा तत्र सपूर्वत्वं वर्तते खलु, तेनैव सम्बन्धे जाते सति पश्चात् पतिशब्देपि पुनर्व्यापारे मानाभावात् इति भावः। अर्थात् पुनः पतिशब्दः यः अत्र वर्तते तेन सह अत्र पुनस्तु सम्बन्धः न भवति इति। केवलेन पतिशब्देन अत्र सम्बन्धः वर्तते अनुपसर्जनात् इति अनुवृत्त्या लब्धस्य अधिकारस्य इत्यत्र प्रमाणं नास्ति। परन्तु तदन्तेन सह सम्बन्धः वर्तते, तदन्तेन उपसर्जनभूतेन सह सम्बन्धः वर्तते इत्यत्र सूत्रे एव सपूर्वस्य इति पदं प्रमाणभूतं भवति इति भावः। सम्यक् इति कश्चन सैद्धान्तिकः विचारः तु अस्ति अत्र। तेनेति मूले उक्तं खलु, तेन बहुव्रीहावपि इत्युच्यते। कथयति अनुपसर्जनत्वस्य पत्यन्तविशेषणत्वेन इत्यर्थः इति खलु। अग्रे यज्ञसंयोगग्रहणम् अनुवर्त्य प्राप्तविभाषा कुतो न स्यादित्यत आह। अग्रिमः तद् अग्रिम उदाहरणविषये चर्चा। तर्हि रूपद्वयं लब्धं नाम बहुरीहौ अपि अत्र भवति इत्युक्तं खलु। अतः प्रकृते दृढपत्नी, मूले दृढपती इति जातमस्ति, तत्र नकारः अपि योजनीयः। दृढपत्नी इत्यपि एकं रूपं नत्वपक्षे भवति, नत्वाभावपक्षे दृढपतिः इति अपि च अपरं रूपम् अत्र भवति। सम्यक्। ततः अग्रे उच्यते, मूले रूपद्वयमस्ति खलु, वृषलपत्नी वृषलपतिः। कथयति यज्ञसंयोगग्रहणम् अनुवर्त्य प्राप्तविभाषा कुतः न स्यात् इत्यतः आह। नाम पूर्वमुक्तं खलु अप्राप्तविभाषा एषा वर्तते, नाम यज्ञसंयोगे इत्यस्य अनुवर्तनमत्र न भवति, अतः अप्राप्तविभाषा एषा वर्तते। परन्तु पूर्वपक्षः उपस्थाप्यमानः वर्तते, नाम यज्ञसंयोगग्रहणम् अनुवर्त्य
प्राप्तविभाषैव अत्र कुतः न स्वीक्रियते इति तदर्थं कथयति इत्यतः आह अतः आह अतः कथयति किं कथयति वृषलपत्नीति मूलस्तु वृषलपत्नी वृषलपतिः कथयति पाति रक्षति इति पतिः वृषलस्य पतिः स्त्री इति विग्रहः एवं खलु नाम वृषलस्य पतिः नाम वृषलस्य रक्षणं करोति या सा पतिशब्दः स्त्रियः कृते अपि वक्तुं शक्यते रक्षकादिषु अर्थेषु वा न वा अस्ति सः पुंसि एव तथापि एवं खलु वृषलस्य पतिः स्त्री इति विग्रहः कथयति अपशूद्राधिकरणे शूद्राणां यज्ञाधिकारनिराकरणात् इह यज्ञसंयोगाभावात् अप्राप्तमेव नत्वं विभाष्यते इति भावः एवं खलु अपशूद्राधिकरण नाम तत्र मीमांसादिषु वा तत्र शूद्राणां यज्ञाधिकारः नास्ति इति तत्रापि कारणम् अस्ति अत्र भेददृष्टिः न स्थापनीया अस्माभिः कारणमस्ति अत्र किं कारणमस्ति तन्नाम शूद्रः कः आदौ तदवगन्तव्यं समाजे तादृशः कश्चन वर्गविशेषः यः ब्राह्मणवत् पठितुमपि न शक्तवान् क्षत्रियवत् योद्धुमपि यस्य सामर्थ्यं नागतं वैश्यवत् व्यापारमपि यः कर्तुं न शक्तवान् तस्य कृते उक्तम् अस्तु भवता एतत् कर्मत्रयं न क्रियते भवान् अस्य वर्णत्रयस्य गृहे गत्वा किमपि कार्यं करोतु भवतः कृते वृत्तिः दास्यते भवतः अपि जीवनं प्रचलिष्यति भवान् अपि सुखी भविष्यति तर्हि तस्य कारणान्तरैः नाम तस्य जीवने तादृशानि कारणानि सम्पन्नानि इति कृत्वा सः यज्ञादीनि कार्याणि कर्तुम् अपेक्षिताः भवन्ति याः विद्याः यासां विद्यानाम् अपेक्षा भवति तासां विद्यानां सः अर्जनं कर्तुं न शक्तवान् तर्हि यज्ञादीनां विधानमेव सः न जानीयात् यदि तर्हि कथं वा यज्ञं कुर्यात् साक्षात् तथैव यथा सामान्यस्य कस्यचित् विद्यालयस्य कश्चन सामान्यः कर्मकरः भवति प्यून् इति वदामः यस्य कृते तं वयम् अविचिन्त्य अथवा साक्षात् IAS अधिकारिणः आसने उपवेशयामः चेत् कार्याणि भविष्यन्ति वा न खलु भविष्यन्ति यथा अद्य तथा तस्मिन् काले आसीत् तस्य नाम अर्हता न तावती तेन विद्या न अर्जिता तस्य तथा योग्यता नास्ति यत् सः यज्ञं कुर्यात् इति परन्तु अत्र स्मर्तव्यं यदि स एव शूद्रकुलोत्पन्नः सम्यक्तया विद्याम् अर्जयेत् सामर्थ्यम् अर्जयेत् तर्हि सः स्वसामर्थ्येन निश्चयेन यज्ञं कर्तुं शक्नोति क्लेशः एव नास्ति यः कोऽपि निषेधोऽपि नास्ति ये तत्रापि भेदभावं कुर्वन्ति तेभ्यः महद्भ्यः नमस्कारः अर्थात् तन्न युज्यते एवं खलु जन्मसमये तु सर्वे मूर्खाः भवन्ति पश्चादेव खलु विद्यार्जनेन स्वस्ववैदुष्यम् अथवा तत्तत् कर्मणि निष्णाताः भवन्ति अतः कृत्वा तादृशवर्गाय भवान् सेवां करोतु यज्ञादिकम् अन्ये वयं द्रक्ष्यामः इति उक्तम् अतः तदेव अत्र प्रसङ्गः नाम अपशूद्राधिकरणे शूद्राणां यज्ञ अधिकारनिराकरणात् इह यज्ञसंयोगाभावात् अप्राप्तमेव नत्वं विभाष्यते इति भावः एवं खलु अतः नत्वं भवति वृषलपत्नी वृषलपतिः इति रूपद्वयं भवति एव इति भावः कथयति आक्षिपति अथेति कथयति आक्षेपारम्भद्योतकः अथशब्दः प्रश्नद्योतको वा अथ इति यः शब्दः वर्तते सः आक्षेपारम्भद्योतकोऽपि भवति किञ्च प्रश्नद्योतकोऽपि भवति तत्र कोशप्रामाण्यमपि ददाति अग्रे कथयति मङ्गलानन्तरारम्भप्रश्नकार्सनेषु अथो अथ एतद्वयं भवति अथो इत्यपि भवति ओदन्तः निपातः अथो इत्यपि भवति अथ इत्यपि भवति
सम्यक् इत्यमरः नाम कोशकारः एवं कथयति इति भावः। सम्यक्। अग्रे कथयति वृषलस्य पत्नी इति व्यस्ते कथमिति चेन्न नाम तर्हि वृषलस्य पत्नी एवमपि खलु विग्रहः उच्यते। तत्र पत्नी इति कथं प्रयोगः कृतः? यज्ञाधिकारः एव नास्ति। वृषलस्य पत्नी इति व्यस्तवाक्यं यद् वर्तते नाम विग्रहवाक्यं यद् वर्तते तत्र पत्नी इति कथमुच्यते? अथवा समस्तपदत्वेन तत्र विग्रहं नापि कुर्मः, पत्नी इत्येव यदि कथयामः तर्हि तत्र न त्वं वक्तव्यं केन वक्तव्यं पत्युर्नो यज्ञसंयोगे इत्यनेन एव खलु वक्तव्यम्। अतः तत्र कथं पत्नी इति? यज्ञसंयोगः नाम यज्ञाधिकारः वृषलानां न भवति, अतः तत्र न त्वमपि कथम् एवं खलु कथयति। नाम अयम् आक्षेपः अस्ति तदेव मूले। अथ वृषलस्य पत्नी इति व्यस्ते कथमिति चेत् नाम कथम् अत्र न त्वं भवेत् न त्वाश्रितः ङीश्च भवेत् इति चेत् न इत्युच्यते। कथयति ततश्च सपूर्वत्वाभावात् अत्र सपूर्वत्वाभावात् न प्रकृतिसूत्रेण नत्वविकल्पः नाम एतेन सूत्रेण नत्वविकल्पः न भवति। कुतः? यज्ञसंयोगाभावान् न च पूर्वसूत्रेण अपि च प्राक्सूत्रेण अपि अत्र नत्वं न भवति। यतोहि उभयोः नाम प्रकृते यज्ञसंयोगत्वं न भवति। कुतः? यतोहि वृषलस्य यज्ञाधिकारः एव नास्ति, वृषलो नाम शूद्रः। कथयति अतो वृषलस्य पत्नी इति अनुपपन्नमित्याक्षेपः। अतः वृषलस्य पत्नी इति प्रयोगः अत्र वृषलप्रसङ्गे अनुपपन्नः नाम न सिद्धः न सिद्ध्यति इति भावः एवं खलु इति आक्षिपति। कथयति इति चेत् न यदि एवं भवान् कथयति तर्हि तथा न शङ्कनीयम् एवं खलु इत्याक्षिपसि चेत् न एतद् युक्तं एतद् युक्तं नास्ति। भवान् एवं यदि आक्षिपन्नस्ति अत्र वृषलस्य पत्नी इति प्रयोगः सिद्ध्यति सम्भवति। कथं सम्भवति? तदग्रे प्रतिपाद्यते। पत्नी वेति मूले उच्यते पत्नी इव पत्नी इत्युपचारात् इति एवं खलु तत्र पत्नी इव पत्नी एवं रीत्या उपचारात् इदं साध्यते। तत्र व्याख्याता कथयति यज्ञसंयुक्तायां द्विजभार्यायां यः पत्नीशब्दः व्युत्पादितः तस्यैव शूद्रस्त्रियामपि अयज्ञसंयुक्तायां पाणिग्रहणादिधर्मपुरस्कारेण गौण्यावृत्त्या प्रयोगः यथा गङ्गायाम् इति स्त्रीलिङ्गस्य तीरे प्रयोगः इति एवं खलु नाम तत्र पत्नी इव पत्नी इति उपचारात् क्रियते। अर्थात् एवं रीत्या लक्षणाम् आश्रित्य प्रकृते यथा ब्राह्मणस्य स्त्रीणां तत्र यज्ञसंयोगः भवति तद्वत् वृषलस्य स्त्रियः अपि तत्र पाणिग्रहणादिधर्मकर्मणि संयोगः भवत्येव खलु। साक्षात् ब्राह्मणकर्मसु ये यज्ञाः विहिताः वर्तन्ते तेषां यज्ञानाम् अधिकारः यद्यपि साक्षात् शूद्राणां नापि स्यात्, परन्तु तत्तुल्याः अथवा तत्सदृशाः अन्येपि यज्ञाः केचन वर्तन्ते विवाहसंस्कारादयः तत्र संयोगः भवत्येव खलु वृषल्याः अपि यथा तत्र ब्राह्मणादीनां पत्नीनां भवति। अतः तदेव गौण्यावृत्त्या पुरस्कृत्य गौणीं वृत्तिं पुरस्कृत्य लक्षणाभेदविशेषः एषः कः गौणीवृत्तिः यथा गङ्गायाम् इति स्त्रीलिङ्गे तीरः न गङ्गायां घोषः इत्युच्यते खलु। तर्हि गङ्गायां कोऽर्थः? तीरः इत्यर्थः। वस्तु गङ्गातीरः भवति वा? न खलु। तद्वद् अत्रापि लक्षणया
एषापि ब्राह्मणपत्नीवत् पत्नी अस्ति इति उच्यते। यद्यपि यज्ञसंयोगः अत्र नास्ति, तथापि अत्र एवम् उपचारात् प्रयोगनिर्वाहः क्रियते। अत्र प्रामाण्यमपि व्याख्याता यच्छन्नस्ति। अन्ये च अत्र केचन विचाराः सन्ति, तान् विचारान् अग्रिमपाठे विचारयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 22 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।